अभिवादये अहमस्मि गवीषद् द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नीस् नगरे फ्रांस् देशस्य राष्ट्रपतिना इमानुएल मैक्रोन् इत्यनेन सह कुर्यात् द्विपक्षीयम् उपवेशनम्। भारत इनोवेट्स 2026 इत्येतत् अपि समुद्घाटयेत् असौ। विश्रान्तिस्थले प्राप्ते सति भारतीय समुदायेन कृतं प्रधानमन्त्रिणः भव्यस्वागतम्। पारम्परिकनृत्यानि सांस्कृतिकप्रस्तुतयः च स्वागतक्रमे प्रस्तुतानि जातानि। प्रधानमन्त्रिणं द्रष्टुं जनेषु अत्युत्साहः दृष्टिङ्गतः। अभिषेक बनर्जी इत्येतमालक्ष्य अन्वीक्षणाभिकरणानि कठोरतां प्रदर्शयन्ति। अनधिकृत हस्ताक्षर प्रकरणे केन्द्रीयान्वीक्षणाभिकरणस्य समक्षं पुनः भवेत् असौ उपस्थितः। तत्रैव प्राथमिक शिक्षक नियोजन वञ्चनाक्रमे श्वः प्रवर्तन निदेशालयः करिष्यति पृच्छाम्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्यस्य बृहत् उद्घोषणम् असौ कथितवान्। अद्य जायेत ईरान देशेन सह शान्तिसहमतिः। शीघ्रमेव हॉर्मुज़ स्ट्रेट् इत्यस्य उद्घाटनमपि उद्घोषितवान् असौ। अपरत्र ईरान देशेन ट्रम्प कथनेषु प्रश्नाः समुत्थापिताः। महिलावर्गीयाम् ICC T20 इत्याख्यायां विश्वचषकप्रतियोगितायाम् अद्य भारतीयं दलं पाकिस्तानदलविरुद्धं स्पर्धाभियानं कुर्यात्। हरमनप्रीत इत्येतस्याः नेतृत्वे भारतीयदलस्य लक्ष्यं द्वितीयकीर्तिमानार्थं भवेत्। प्रधानमन्त्री नरेन्द्र मोदी फ्रांस् देशस्य यात्राक्रमे नीस् इत्यत्र सम्प्राप्तः। विमानस्थानके तदीयं भव्यं स्वागतम् अभवत्। अभिनन्दनं च तत्रैव समभवत्। प्रधानमन्त्री मोदी स्वकीययात्रावधौ फ्रांस् देशस्य राष्ट्रपतिना इमानुएल मैक्रोन् इत्यनेन सह द्विपक्षीयोपवेशनं कुर्यात्। सहैव अद्य नीस् नगरे आयोज्यमानं भारत इनोवेट्स 2026 इत्याख्यं नवाचारपरं सम्मेलनमपि असौ समुद्घाटयेत्। फ्रांस् देशे नीस् नगरे प्रधानमन्त्रिणः भव्यं स्वागतम् अभवत्। विश्रान्तिस्थले अपि सांस्कृतिककार्यक्रमैः प्रधानमन्त्रिवर्यस्य अभिनन्दनं स्वागतोत्सुकैः कृतम्। प्रधानमन्त्रिणः स्वागतार्थं समागतेन जनसमूहेन जय श्रीराम, भारत माता की जय अथ मोदी मोदी इत्येतानि उद्घोषवाक्यानि कथितानि। प्रधानमन्त्रिणः अभिनन्दनक्रमे अनेक सांस्कृतिकप्रस्तुतयः प्रदर्शिताः। एतस्मिन् अवसरे कलाकारा इजाबेल एना इत्येषा कथकप्रस्तुतिं, क्लोए रोमेरो इत्यसौ ओडिसी प्रस्तुतिं, मरियन्ना बियादेने इत्यसौ च भरतनाट्यमाधृतां सामूहिकप्रस्तुतिं कृतवत्यः। एषा सामूहिकप्रस्तुतिः इकोज़ ऑफ ट्रेडिशन स्पिरिट ऑफ इनोवेशन इत्यनेन नाम्ना ख्याता जाता। केन्द्रीय गृहमन्त्री अमित शाहः जनसाङ्ख्यिकीय परिवर्तनानि आलक्ष्य एकस्य समुपवेशनस्य अध्यक्षतां विहितवान्। असौ आयोगाय सीमावर्तिजनपदेषु जनसङ्ख्या संरचनासु जायमानपरिवर्तनानाम् अध्ययनाय निर्देशान् प्रख्यापितवान्। समुपवेशने गृहमन्त्री आयोगाय एतदपि उक्तवान् यत् सीमावर्तिनां क्षेत्राणां महानगराणाम् औद्योगिकनगराणां च यात्रां प्रकृत्य स्थितेः आकलनं करणीयम्। एतदर्थं समितेः सदस्यैः महानगराणाम् औद्योगिकीयानां लघुनगराणां चापि यात्रा कर्तव्या। अवधातव्यमस्ति यत् प्रधानमन्त्री मोदी 25-द्विसहस्राब्दिके अगस्त मासस्य 15 दिनाङ्के रक्तदुर्गस्य प्राचीरात् एतस्याः समितेः घोषणां विहितवान् आसीत्, या औपचारिकरूपेण ऐषमः मे मासस्य 26 दिनाङ्के सङ्घटिता अभवत्।
न्यायमूर्तिः प्रकाशप्रभाकरः नावलेकरः एतस्याः समितेः अध्यक्षः अस्ति। समितेः प्रथमं समुपवेशनं सम्पन्नं। कार्याणां च विधानाय कार्यसूची अपि सज्जिता अस्ति। गृहमन्त्रालयः एतस्मै समित्यै सुचारुरूपेण सर्वसम्भवं साहाय्यं लॉजिस्टिक्स अर्थात् संभारतन्त्रसम्बद्धं साहाय्यं प्रदास्यति इति। केन्द्रप्रशासनस्य 12 वर्षपूर्त्यवसरे केन्द्रीयमन्त्री नितिन गडकरी नागपुरे आयोजितां पत्रकारपरिषदं सम्बोधितवान्। असौ तत्र उक्तवान् यत् विगतेषु 12 वर्षेषु मोदीप्रशासनेन निर्धनकल्याण सुशासन विकास इत्येतानि केन्द्रीकृत्य देशः नवभारतदिशि अग्रेसरः कृतः इति। मोदी जी के नेतृत्व में भारत सरकार का जो प्रवास है, ये अपने आप में बड़ा विकास का एक इतिहास है। आयुष्मान भारत में जो गरीब परिवार है, जो अपने स्वास्थ्य विषयक तकलीफों का उपचार नहीं कर सकते थे, उन सबको 60 करोड़ लोगों को आयुष्मान योजना का फायदा मिला है और 5 लाख रुपए तक का स्वास्थ्य का कवरेज मिला हुआ है। हमारी पीएम उज्ज्वला योजना में 11 करोड़ महिलाओं को कनेक्शन मिला है, परिवारों को। नवदिल्ल्याः ICAR इत्येतस्य परिसरे अखिल भारतीय राष्ट्रिय शैक्षिक महासंघस्य भारतीय कृषि अनुसंधान परिषदः कृषि कृषक कल्याण मंत्रालयस्य च संयुक्त तत्त्वावधाने द्विदिवसीयस्य राष्ट्रीय सम्मेलनस्य आरम्भः अभवत्। एतस्य सम्मेलनस्य विषयः अस्ति विकसित भारत 2047 इत्येतदर्थं धारणक्षमा कृषिः परंपरा प्रौद्योगिकी मूर्तपरिणामः च इति। एतस्मिन् सम्मेलने देशस्य शिक्षाविदः वैज्ञानिकाः शोधकर्तारः कृषिविशेषज्ञाः च सम्मिलिताः भवन्ति। सम्मेलनस्य उद्घाटनसत्रे लोकसभाध्यक्षः ओम बिड़ला इत्यसौ उक्तवान् यत् विकसित भारतस्य निर्माणस्य सुदृढतमः आधारः कृषिः अस्ति। असौ उक्तवान् यत् जलवायुपरिवर्तनस्य जलसङ्कटस्य परिवर्तमानस्य च ऋतुकालस्य समाह्वानानि सम्मुखीकरणाय आधुनिकप्रविधेः नवाचारस्य योग्यबीजानां स्थायिकृषेः च वर्धापनं करणीयं भविष्यति। विकसित भारत परार्थं लक्ष्यार्थम् असौ कृषकाणां समृद्धीकरणं कुञ्जीत्वेन संसूचितवान्। हमें जमीन की गुणवत्ता, फर्टिलाइजर का कम से कम उपयोग, प्राकृतिक खेती की ओर बढ़ना, टेक्नोलॉजी का उपयोग करके लागत कम करना, उत्पादन बढ़ाना और हमारी बीज की क्वालिटी, बीज के नए जो भी समय समय पर बीज के नए इनोवेशन हो रहे हैं उस दृष्टिकोण से विचार करना। और जो कृषि के अंदर बीमारियां लग जाती है और कई बार बीमारियां ऐसी होती है जो नई बीमारियां होती है, उसके लिए भी रिसर्च करना। ये सारे विषयों पर आप 2 दिन तक चर्चा करेंगे। तृणमूल कांग्रेस इत्येतस्य दलस्य राष्ट्रीय महासचिवस्य अभिषेक बनर्जी इत्येतदर्थम् आगामि दिवसाः निरीक्षणपरया समस्यया भरिताः भवेयुः। अद्य प्रभृति 3 दिनानि यावत् तेन विभिन्नप्रकरणेषु 3 निरीक्षणाधिकारिणां सम्मुखम् उपस्थितेन भवितव्यम्। छद्म हस्ताक्षर प्रकरणे CID अर्थात् अपराध गवेषण विभागेन अभिषेक बनर्जी इत्यसौ भवानी भवने आहूतः अस्ति। अतः पश्चात् सोमवासरे प्राथमिक शिक्षक नियुक्ति भ्रष्टाचार प्रकरणे प्रवर्तन निदेशालयेन तस्मै CGO कॉम्प्लेक्स इत्यत्र स्थिते स्वकार्यालये उपस्थातुं निर्देशः प्रदत्तः। अथ मंगलवासरे कथितोत्तेजक टिप्पणी प्रकरणे पुनः भवानी भवने CID इति अपराध गवेषण विभागस्य सम्मुखम् उपस्थातुम् अभिषेक बनर्जी इत्येतस्मै निर्देशाः प्रख्यापिताः सन्ति। केन्द्र प्रशासनेन लेफ्टिनेंट जनरल इत्युपाधिभूषितः धीरज सेठ इत्यसौ भारतीय सेनायाः अग्रिम प्रमुखत्वेन नियुक्तः। सः ऐषमः जून मासस्य 30 दिनाङ्के दायित्वग्रहणं कुर्यात्। वर्तमानः सैन्यप्रमुखः लेफ्टिनेंट जनरल इत्युपाधिभूषितः उपेन्द्र द्विवेदी तद्दिवसे एव सैन्यसेवाभ्यः निवृत्तः भविष्यति। अवधेयमस्ति यत् वर्तमाने लेफ्टिनेंट जनरल धीरज सेठ इत्यसौ उपसैन्यप्रमुखपदे कार्यरतः अस्ति। असौ खड़गवासला स्थितायाः राष्ट्रीय रक्षा अकादम्याः भूतपूर्वछात्रः अस्ति। प्रायः 14 दशकीये
स्वकीये भव्ये सैन्यजीवने तेन परिचालन रणनीतिकक्षमता विकास संस्थागतक्षेत्रेषु व्यापकः अनुभवः समर्जितः अस्ति। भारतीयसेनायाः युद्धक्षमतानां संवर्धने दीर्घकालिके च आधुनिकीकरणे तस्य महद्योगदानमस्ति। अनेन सहैव विभिन्ने समाह्वानसमये परिचालनपरे वातावरणे प्रतिस्तरं नेतृत्वपरिचालनस्य अनुभवः तदीयः अस्ति इति अवधातव्यः विषयः। शरीरात्ममनसां संतुलनस्य सन्देशयोजकः योगः वर्तमाने भारतस्य वैश्विकं जनान्दोलनत्वेन प्रसिद्धः अस्ति। प्रतिवर्षं जून मासस्य 21 दिनाङ्के आयोज्यते अन्ताराष्ट्रिययोगदिवसः, यः न केवलं स्वस्थां जीवनशैलीं संवर्धयति अपितु मानवेभ्यः मानसिकोद्वेगमुक्तस्य सन्तुलितस्य सकारात्मकजीवनस्य च दिक् अपि प्रदर्शयति। एतस्मिन् वर्षे अन्ताराष्ट्रिययोगदिवसस्य मुख्यः कार्यक्रमः पश्चिमबङ्गालस्य राजधान्यां कोलकातानगर्यां नियतः अस्ति। एतस्मिन् च विषये आयुषमन्त्रालयस्य सचिवः वैद्यः राजेश कोटेचा इत्यसौ उक्तवान्। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्यस्य बृहत् उद्घोषणं समक्षम् आगतम्। असौ विज्ञापितवान् यत् अद्य ईरान देशेन सह शान्तिसहमतिः जायेत। शीघ्रमेव होर्मुज़ स्ट्रेट् इत्यस्य अपि उद्घाटनम् असौ विज्ञापितवान्। अपरत्र ईरान देशेन ट्रम्प इत्यस्य कथनेषु प्रश्नाः उत्थापिताः सन्ति। बीसीसीआई इत्येतस्य नाम भारतीय क्रिकेट नियन्त्रणमण्डलस्य कनिष्ठ क्रिकेट समितिः आगामि श्रीलङ्का यात्रायै भारतस्य पुरुषवर्गीयस्य अन्तरेकोनविंशति वर्षदेशीयस्य दलस्य घोषणां विहितवती। एतस्यां यात्रायां तिस्रः एकदिवसीय क्रिकेट स्पर्धाः 2 निकषस्पर्धे च सम्मिलिताः सन्ति, यत्र भारतीयदलनायकत्वं यशवर्धन सिंह चौहान इत्यसौ निर्वहेत्, अथ लक्ष्य रायचन्दानी इत्यसौ दलोपनायकत्वं भजेत। तावत् भारतस्य प्रसिद्धक्रीडकस्य राहुल द्रविड़ इत्येतस्य पुत्रः अन्वय द्रविड़ इत्यसौ अपि एकदिवसीयस्पर्धादले स्थानं प्राप्तवान् इति विशेषः। आईसीसी महिला T20 इत्याख्यायां विश्वचषकप्रतियोगितायाम् अद्य भारतीयं दलं पाकिस्तानदलं विरुध्य स्पर्धाभियानं समारभेत। हरमनप्रीत इत्येतस्याः नेतृत्वे भारतीयदलस्य दृष्टिः द्वितीयकीर्तिमानस्य समर्जनार्थं स्यात्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।